हाटे श्रीजयतीर्थवर्यवचसां चेटे भवत्स्वर्धुनी पाटेरानिलपुल्लमल्लिसुमनो वाटेलसद्वासना पेटे युक्तिमणिश्रियां सुमतिभिः कोटिरकैश्लाघिता साटेका निचयात्मिका मम चिरादाटीकतां मानसे टीकाकृज्जयवर्यसंसदि भवत्येकान्ततो राजते प्राकाम्यं दधते पलायनविधौ स्तोकान्यशङ्काद्विषः लोकान्धीकरणक्षमस्य तमसः सा कालसीमा यदा पाकारातिदिशि प्ररोहति न चेद्राकानिशाकामुकः छाया संश्रयणेन यच्चरणयोरायामि सांसारिका पायानल्पतमातपव्यतिकरव्यायामविक्षोभिताः आयान्ति प्रकटां मुदं बुधजना हेयानि धिक्कृत्य नः पायाच्छ्रीजयराड्दृशा सरसनिर्मायानुकम्पार्द्रया श्रीवायुवंशसुवंशमौक्तिकमणेः सेवा विनम्रक्षमा देवाज्ञानतमो विमोचनकला जैवातृकश्रीनिधेः शैवाद्वैतमताटवे कवलनादावाग्निलीलाजुषः को वादि पुरतो जयेश्वर भवेत्तेवादिकोलाहले नीहारच्छविबिम्बनिर्गतकरव्यूहाप्लुतेन्दूपला नाहार्यश्रुतनूतनामृतपरीवाहालिवाणीमुचः ऊहागोचरगर्वपण्डितपयो वाहानिलश्रीजुषो माहात्म्यं जयतीर्थवर्य भवतो व्याहारमत्येति नः वन्दारुक्षितिपालमौलिविलसन् मन्दारपुष्पावली मन्दान्यप्रसरन्मरन्दकणिका वृन्दार्द्रपादाम्बुजः कुन्दाभामलकीर्तिरार्तजनता वृन्दारकानोकः स्वं दासं जयतीर्थराट् स्वकरुणा सन्धानितं मां क्रियात् श्रीदाराङ्घ्रिणतः प्रतीपसुमनो वादाह वाटोपनिर्भेदातन्द्रमतिः समस्तविबुधामोदावलीदायकः गोदावर्युदयत्तरङ्गनिकरः ह्रीदायि गम्भीरगीः पादाब्जप्रणते जये कलयतु स्वेदासवर्गेऽपि माम् विद्यावारिजषण्डचण्डकिरणो विद्यामदक्षोदयत् वाद्यालीकदलीभिदामरकरी हृद्यात्मकीर्तिक्रमः पद्याबोधततेर्विनम्रसुरराडुद्यानभूमिरुहो दद्याच्छ्रीजयतीर्थराढ्यमुतावद्यानि भिद्यान्मम आभासत्वमियायतार्किकमतं प्राभाकरप्रक्रिया शोभां नैव बभारदूरनिहिता वैभाषिकाद्युक्तयः ह्रीभारेण नताश्च शङ्करमुखाः क्षोभाकरो भास्करः श्रीभाष्यं जययोगिनि प्रवदति स्वाभाविकोद्यन्मतौ बन्धानः सरसार्थशब्दविलसद्बन्धाकराणां गिराम् इन्धानोर्कविभापरी भवझरी सन्धायिना तेजसा रुन्धानो यशसा दिशः कविशिरः सन्धार्यमाणेन मे सन्धानं स जयी प्रसिद्धहरिसम्बन्धागमस्य क्रियात् सङ्ख्यावद्गणगीयमानचरितः साङ्ख्याक्षपादादिनिस्सङ्ख्या सत्समयि प्रभेदपटिमा प्रख्यातविख्यातिगः मुख्यावासगृहं क्षमादमदया मुख्यामलश्रीधुराम् व्याख्याने कलयेद्रतिं जयवराभिख्याधरो मद्गुरुः
आसेनो मरुदंशदाससुमनो नासीरदेशे क्षणात् दासीभूतविपक्षवादिविसरशासे समस्तैनसाम् वासे हृत्सु सतां कलानिवहविन्यासे ममानारतम् श्रीसीतारमणार्चकः स जयराडासीदतां मानसे पक्षे शासनपादपूजनरतः कक्षे कृतोद्यद्दयो लक्ष्यीकृत्य सभातले रटत सत्पक्षेश्वरानक्षिपत् अक्षीणप्रतिभाभरो विधिसरोजाक्षी विहाराकरो लक्ष्मीं नः कलयेज्जये सुचिरमध्यक्षे कृतक्षोभणाम् येनागाहि समस्तशास्त्रपृतना रत्नाकरो लीलया येनाखण्डिकुवादि सर्वसुभटस्तोमो वचः सायकैः येनास्थापि च मध्वशास्त्रविजयस्तम्भोधरामण्डले तं सेवे जयतीर्थवीरमनिशं मध्वाख्यराजादृतम् यदीयवाक्तरङ्गाणां विप्लुषो विदुषां गिरः जयति श्रीधरावासो जयतीर्थसुधाकरः सत्यप्रिययति प्रोक्तं श्रीजयार्यस्तवं शुभम् पठन् सभासु विजयी लोकेषूत्तमतां व्रजेत् इति श्रीसत्यप्रियतीर्थविरचिता श्रीजयतीर्थस्तुतिः।